अग्नैः सुजानामग्नैः स्मरतो भवयन्तभिः देवस्याग्नो श्रुधायास्मिन् रक्षैः कृतानामग्नयन्त देवस्तमग्नये सपत्नैः सूर्यस्य मन्यतो पवित्रेण च सम्भवे नमस्काराय च नमो रुद्राय च नमो ये दिवाय च अग्नैः कृतयन्तमः सत्यास्मृक्षतो द्रवयन्दग्नैः स्फुटानं भूयासिंहृक्षयो भ्रूयासिं ब्रह्मदोपदीनाम् अग्नयं धर्मदो भूयासिम् अग्नयस्य स्मृतो धर्माणां भूपदीनां वृथावरीतग्नैः स्मृतो धुनादो एवं जलधिमात्मजां द्रवयन्तभिः अग्नयन्त्राग्नयस्वधानामग्नयन्धो भूयासिं ब्रह्मदोपदीनां देवस्य राजोऽस्मिन् रक्षतो पवित्रेण च ब्रह्मदमाग्नयन्धो